विषयः व्याप्तिवादः नव्यन्याये। प्रस्तोत प्राचार्यः वसिष्ठत्रिपाठी वाराणसी। अस्मिन् व्याख्याने प्रतिपाद्यविषयाः एवं भवन्ति। पूर्वम् उपोद्घातः, अनन्तरम् अनुमानविषये अनुमितौ व्याप्तिज्ञानापेक्षा च प्रतिपाद्यते। अनन्तरं व्याप्तिविचारः, पञ्चलक्षणीयविचारः, तत्र अव्यभिचरितत्वं सद्धेतुविषयश्च निरूप्यते। तत्र प्रथमलक्षणविवरणं, बहुधा अव्याप्ति अतिव्याप्तिशङ्का तत्परिहारार्थं परिष्काराश्च निरूप्यन्ते। अनन्तरं धूमवान् वह्निः इत्यस्य सत्तायः पिण्डे तथा सत्तावान् जातेः इत्यादीनां परीक्षणं विधीयते। गादाधरीय मथुरानाथीय समाधाने